यो भुवस्तानमूर्जे ददातना महेरणा गजट्टसे यो वस्तिमतमोरदत्तस्य मा जगदेहनः उसतीरिम मातरः तत्मा अरङ्गमामभोगच्चट्टगा गजिन्वता आपो जनगदातनः पृथिवी सां दादाग्निना सां दासा मेसा दातु जगं समगतो अन्तरट्टकं सां दं दद्वागिना सां दं तन्मे सां दकं तु जगं समगतो द्यौ सां दासादित्येन सां दासा मेसा दातु जगं समगतो पृथिवीतां तिरन्तरट्टकं सां तिर्द्यौ सां तिर्दिशस्तां तिरवां दरदिशास्तां तिरग्निस्तां तिर्वायुस्तां तिरादित्यस्तां तिश्चन्द्रमा तां तिर्नक्षत्राणि तां तिराभस्तां तिर ओटदगस्तां तिर्वनस्पतगस्तां तिर ओसां तिदिशस्तां तिर्नवां दरदिशास्तां तिरग्निस्तां तिर्वायुस्तां तिराभस्तां तिहोटदगस्तां तिर्वनस्पतगस्तां तिर्गौस्तां तिरजासा तिपुरुषस्तां तिब्रह्मतां तिब्राह्मणस्तां तिस्तां तिरेवतां तिस्तां तिर्मे अत्तुसां तिः तयागगुं सां जातर्वसां जावक्यं दिपदे चतुष्पदे ततां तिङ्करोऽपि सां तिर्मे अत्तु सां तिः एकस्त्रे चक्रे चतुर्थे तपो भेदा प्रतिष्ठा श्रद्धा सत्यं धर्मस्तेतानि वो तिष्ठं तपनो तिष्ठं दुमागस्त्रे चक्रे चतुर्थे तपो भेदा प्रतिष्ठा श्रद्धा सत्यं धर्मस्तेतानि मामाहादिषुः उदागिडात्मागिडो दोटति नागुं मृधेनो पर्जन्यत्तदुष्मेनो दस्तामृदागुं वनो तच्चट्टुर्धेपकितं पुरस्ताच्छुक्रमुच्चरद पश्येम सरदत्तदं जीवेम सरदत्तदं नन्दाम सरदत्तदं मोदाम सरदत्तदं बबाम सरदत्तदगं तृणवाम सरदत्तदं बभ्रवाम सरदत्तदमदीदा जाम सरदत्तदं जाक्तसौर्यं दृशे यमुदकान्मखतोन्नमां बिभ्राजमानस्तनिरस्तमत्या तमामिडबोलोगिधाट्टस्तोऽन्याभिभत्यन्मनदा पुनादो ब्रह्मणश्चोदण्डति ब्रह्मणहानेस्तो ब्रह्मण आपपनमसितारितेयं पृथिवी ब्रह्मणा महीतारितमेनेन मगधं दरिष्टं दिवं दादार पृथिवीकं ततेभा यदघं वेद तदघं दारिकादिवामद्वेदो दिवित्रसदे मेधामनीचे मामि सदागुं समेचे बोधस्य भव्य चापरुद्धे तन्वमागुरगानि सर्वमागुरगानि आबिर्घे बिर्गततो न भूढमाप्याय जगति भो वर्धमानः यथा स्तोतृभ्यो भजगोत्रानुजाजुभोगिट्टबाजो अत ते अस्यावां ब्रह्म प्रापादिट्पतन्नो माहादीद ॐ सां धिः सां धिः सां धिः हिरण्यशृङ्गं वरुणं प्रपत्ये तीर्थं मे देगिजायुतः यन्मया भुक्तपदासूनां पापे व्यज्य प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्र वरुणा बृहस्पतिस्तपिता च पुनन्तु पुनः पुनः नमोऽग्नये त्वमते नमगिन्द्राय नमो वरुणाय नमो वारुण्ये नमोऽभ्यः यतपाङ्ग्रूरं व्यतभेद्यं व्यतसा दन्दतपगच्छदात् हत्यासनानि दीपानाद्यच्च मुग्रा प्रतिग्रहात् तन्नो वरुणो राजा पाणिनाख्यममरुषदो सोगमपापो विरजो निर्मुक्तामुक्तकिल्बिषः नागत्य पृष्ठमारुह्य गच्छ ब्रह्मतलोकताम् यप्चाप्सु वरुणस्य पुनात्मकमरुषणः इमं मे गङ्गे यमुने सरस्वते स्रदेत्य स्वाभगं सजधापरुष्णया असिग्निका मरुद्रते भृतत्वयात्ये गेतुनुक्यासुटोमया इदं च सत्यं जापेत्या तमसोऽद्यजायत तथो रात्रिजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विसप्तमषदो वसि सूर्या चन्द्रमसो धाता गता पूर्णमकल्पयत दिवञ्च पृथिवीं छान्तरिक्षपथो सुमः यत्पृथिव्यागुं रजस्तमां दरिक्षेभिरोजसि इमागत्तथापो वरुणः पुनात्मकमर्षणः पुनन्तु बसवः पुनातु वरुणः पुनात्मकमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता। एष पुण्यकृतां लोकां एष मृत्यो हिरण्मयं द्यावा पृथिव्यार्हिरण्मयगुं सगस्त्रदगुं सुवः सनः सगुं सिषादि आर्द्रं जलधि ज्योतिरगमस्मि ज्योतिर्जलधि ब्रह्मागमस्मि योगमस्मि ब्रह्मागमस्मि अहमस्मि ब्रह्मागमस्मि अहमेवाहं वाञ्छिको विस्वाहा अकार्यकार्यवकीर्णे त्रेणो ब्रोणः गुरुतल्पकः वरुणो पापकवर्षणत्तत्मां पापां प्रमुच्यते रजो भूमिस्तभागं राजगत्तप्रपरं दिधीराः आक्रां समुद्रप्रथमे विधर्मं जनकं प्रजा भुवनस्य राजा वृषा पवित्रे अतिसाढोऽहं व्यमृगत्तो मोमामृते सुभानगिन्दोः। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी तत्तिरस्तु नः तत्यर्मानुषेभ्यः ऊर्ध्वञ्जुगातु तन्न अस्त्यधिपते सञ्चतुष्पते। ॐ शान्तिः शान्तिः शान्तिः। उतुत्तमं वर्णपादपद्मदपादभं दिवस्तमग्रस्थिताय अथ वयमादिष्टं व्रतेतमानामसो अतिथये स्याम अस्तब्राह्मणामडपो अन्तरिक्षहुवेदप्रतिमानं पृथिव्या आसीदद्वित्वा भुवनानि सम्रा वित्वेत्तानि वरुणस्यं व्रतानीं यज्ञं झेतं वरुणतें भेजने विद्रोगं मनुष्याचरामसे अतिथ्येगत्तमधर्मायुजा विभवानस्तस्मादेन सो देवरीरिणः कितवासो यत्तिरुपूर्णदेवेद्भागा सत्यबुधगण्ड विद्मा सर्वादा विट्टसुतिरेव अदादेद्याम वरुणप्रियातः अवतेहेनो वर्णमेज्ञभिरीमहे अविर्भिः बृहन्नत्तभ्यं ते सन्देदागं च शिष्यति कृतानि मध्यं जपुं तत्त्वायाभिब्रह्मणा बन्धमानस्तदादास्ते यजमानो अविर्भिः अहेडमानो वरुणे गभो तिर्दगं समानः युप्रमोषीः आयुरासा आस्ते सुप्रजात्तमासा आस्ते अजातवनस्यामासा आस्ते उत्तरां देवगिज्यामासा आस्ते भूयोगविट्करणमासा आस्ते दिव्यं दामासा आस्ते विश्वं प्रियमासा आस्ते यतनेन कविषासा आस्ते ततस्यात्र वृद्ध्यात् ततस्मै देवारासन्दा तदग्निर्देवो देवेभ्यो वनते वयमग्नेर्मानुषाः इष्टं च वेदं च उभेतनोद्यावा पृथिवी अगुं गदत्पादा इह गतिर्भावस्तेदं च नमो देवेभ्यः। ॐ ध्रुपदादिवेन्वभुजानः छिन्नत्वात्तेमलादिवा पूतं पवित्रे नैवाज्यम् आपत्सन्धं धमैनतः भोर्भवत्तु भो भोर्भवत्तु भो भोर्भवत्तु वः भुवोऽध्याय भुवोऽध्याय भुवोऽध्याये नृम्णाय नृम्णं नृम्णाय नृम्णं नृम्णाय नृम्णं निदां योगाय निदां योगाय निदां योगाय एकत्मे गत्मे तु भर्णज्योतिः एवं वेद इत्यपनिषदं सहना भवतु सहनो भुनक्तु अहमेऽन्यङ्करबाबहै तेजस्विनापचेदवत्तमाविद्विषाबहै। ॐ शान्तिः शान्तिः शान्तिः। स्वस्ति नो विमेधावत्विनाभगः स्वस्ति व्यतेतितनर्वर्णः सत्यभूषा बृहस्पतिं सुप्तिभूषा असुरो ददातु न सत्यव्या वा पृथिवीषु चेतुना स्वस्तगे वायुमुपप्रभावहे ओमं सत्यभुवानस्य बृहस्पतिः सर्वागणं स्वस्तगे स्वस्तग आदित्यादो भवन्तु नः स्वे देवानो अद्य स्वस्तगे वैत्वानरोपतो रग्निस्वस्तगे देवा बन्धुभव स्वस्तगे स्वस्तिनो रुद्रपात्तं वादः सत्यमित्रा वरुणा सत्यमित्रे रेवते स्वस्ति नगेन्द्रश्चाग्निश्च स्वस्तिनो अदिते कृते सत्यबन्धा मनुजरेव सूर्याजं द्रवसाभिव पुनर्दधदाग्नदाजानतां दावेमहे स्वस्तगधं दाट्टमनिष्टनेभिर्महद्बोधं वागदं देवतानाम्। असुरग्नामिन्द्राभगं सबत्तो बृहद्बहो नाम सुगारोगे वा अगं गोपच भां गिरधं गरं दत्तत्यास्ते यन्मनसा च दाक्ष्यं प्रयातपानिशरणं प्रपद्ये स्वस्ति सम्भादे अभयन्नो अस्तु। स्वस्ति न इन्द्रो वृद्धस्रावा स्वस्ति न मूढा वित्तमेधाः स्वस्ति नस्ताक्षो अरिष्टनेभिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ आपो भागिदगुं सर्वं वित्त्वा भूतान्यापप्राणापाप वसमहापो पृथमापत्सम्राडापो विराडापत्वराडापच्छन्दागत्यापो ज्योतिगट्याभो गजो गट्यापः देवता भोर्भुवस्सु पराभो। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। గోవిందా గోవిందా గోవిందా.